यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः यस्माक्षरमतीतोऽहम् अक्षरादपि चोत्तमः यतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेवमसम्मूढः जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रं मित्रमुक्तं मया नघ एतद्बुद्ध्या बुद्धिमान् स्यात् तद्गत्यश्च भारत श्रीभगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यत् ज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्वेऽपि नोपजायन्ते प्रलयेन वचन्ति च त्वमयो निर्महद्ब्रह्म तस्मिन् गर्भं ददाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मुक्तयः सम्भवन्ति याः तासां ब्रह्ममहद्योनिः अहं बीजप्रदः सत्त्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः निबध्नन्ति महाभावो देहे देहिनम् अव्ययं तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयं सुखसङ्गेन बध्नाति ज्ञानसङ्गेन च नघ रजो रागात्मकं विद्धि कृष्णासङ्गसमुद्भवं तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनं त्वमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादायस्य निद्राभिः तन्निबध्नाति भारत सत्त्वं सुखे सञ्जयति रजः भारत ज्ञानमावृत्य तु तमः प्रमादे संयत्यत्कुत रजस्तमश्चाभिभूय सत्त्वं भवति भारत रजसत्त्वं तमश्चैव तमसत्त्वं रजस्तथा. ಧನ್ಯವಾದಗಳು.